अधुना अहं श्रीमद्भगवद्गीतायाः अष्टादशाध्यायस्य अष्टत्रिंशत् श्लोकस्य व्याख्यानं कर्तुं गच्छामि। यत्र राजससुखस्य विषये यत्र वर्णनम् अस्ति, विषयेन्द्रियसंयोगात् यतदग्रे मृतोपमम् परिणामे विषमिव तत्सुखं राजसं स्मितं, किं नाम राजसं सुखम् इति जिज्ञासायाम् उत्तरम् एवं कर्तुं शक्यते यत् विषयेन्द्रियसंयोगात् विषयाणाम् इन्द्रियाणां विषयैः इन्द्रियाणां संयोगेन यत् अमृतोपमं सुखम् आदौ प्राप्यते भोगानन्तरं तेषाम् अन्तः भवति, परिणामे तत् सुखं विषवत् भवति, कष्टकरं दुःखदायकं भवति। अर्थात् प्रथमं सुखं प्राप्यते इन्द्रियैः, भोगानन्तरं दुःखम् एव प्राप्यते। एतत् सुखं राजसिकं कथ्यते। सात्विकसुखे किमभवत्? यत् प्रथमं दुःखदं भवति तदनन्तरं सुखदं भवति, यस्य सुखस्य कदापि अन्तं न भवति तत् सुखं सात्विकम् इति कथितं। परन्तु अत्र प्रथमं सुखं पश्चात् दुःखं, यः प्रथमं दुःखं प्राप्य अन्ततो गत्वा अन्तिमे क्षणे सुखं प्राप्नोति तदा तत्सुखं, यः प्रथमं सुखं प्राप्य अन्ततः गत्वा पश्चात् दुःखं प्राप्नोति तदा अन्तिमं जीवनं दुःखमयं भवति, विषादितं भवति, तत् न कोऽपि कामयते। एतादृशं सुखं न कैः अपि इष्यते इति भावः। सर्वे अन्ततः गत्वा अन्तिमक्षणे एव सुखम् अभिलषन्ति, न कोऽपि प्रथमं सुखं प्राप्य अन्ते दुःखं प्राप्नुम् इच्छति। यत् सुखं प्रथमं दुःखं प्रथमं सुखं प्रयच्छति तदनन्तरं दुःखं प्रयच्छति, एतादृशं सुखं न तु एव उत्तमम् अस्ति। एतत् राजसकुटिकस्य अस्ति, एतत् सुखं राजसवर्गस्य अस्ति, यत्र दुःखम् अन्तिमक्षणे प्राप्यते, पश्चात् सुखं प्राप्यते। इदं सुखं प्रथमं यत् सुखं प्राप्तं तत्सुखं न तु सार्वकालिकं, तस्य भोगस्य अनन्तरं तत्र सुखस्य अभावः भवति। एतादृशं सुखं न सार्वकालिकं, क्षणादनन्तरं तत् समाप्तं भवति, यथा क्षीणे पुण्ये मर्त्यलोकं विशन्ति, सुखानाम् अन्ते यथा भोगानाम् अन्ते यथा मनुष्यः पुनः मर्त्यं समागच्छन्ति, अत्र तथैव वर्तते। एतत् सुखं राजसं, राजसं सुखं प्राप्तुं मनुष्ये न कामना भवेत्। सात्विकस्य सुखस्य प्राप्तये सर्वेषु मनुष्येषु कामना भवेत् इति। पुनश्च श्लोकः, विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमं परिणामे विषमिव तत्सुखं राजसं स्मितं। नमो नमः।